इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचिका मुदिता वेतालः। आदौ मुख्यवार्ताः। भारत पाकिस्तान देशौ युद्धविरामे साहमत्यं प्रकटितवन्तौ। ऑपरेशन सिन्दूर इत्यस्य अन्तर्गतं पाकिस्ताने जैशे मोहम्मद अथ च लश्करे तैयब्बा इत्यनयोः आतंकि गुल्मयोः 5 कुख्याताः आतंकवादिनः व्यापादिताः। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः रूस यूक्रेन देशाभ्यां 30 दिवसेभ्यः युद्धविरामस्य आवश्यकतां प्रतिपादितवान्। अपि च अद्य शंघाई नगरे शरसन्धान विश्व चषक स्पर्धायाः द्वितीयस्तरे भारतदेशेन 3 पदकानि विजितानि। अथ वार्ताः विस्तरेण। भारत पाकिस्तान देशौ युद्धविरामे साहमत्यं प्रकटितवन्तौ। विदेश सचिवः विक्रम मिस्री अवोचत् यत् देशद्वयेन सैन्याभियानस्य स्थगने सहमतिः प्रकटिता। अमुना उक्तं यत् पाकिस्तानस्य सैन्य अभियानस्य महानिदेशकः अपराह्ने विषयेऽस्मिन् सहमतिं प्रकटितवान्। विदेश मन्त्रालयस्य स्रोतोभिः सूचितं यत् देशद्वये संवादस्य अन्य विषयस्य च कापि सूचना नास्ति। The Director General of Military Operations of Pakistan called the Director General of Military Operations of India at 15:35 hours earlier this afternoon. It was agreed between them that both sides would stop all firing and military action on land and in the air and sea with effect from 1700 hours Indian Standard Time today. Instructions have been given on both sides to give effect to this understanding. The Directors General of Military Operations will talk again on the 12th of May at 1200 hours. भारतीय सशस्त्र बलैः पाकिस्तानेन कृत उत्तेजक कार्याचरणानां प्रत्युत्तरे तस्य प्रौद्योगिक्या आधारभूत संरचनायां नेतृत्व नियन्त्रण केन्द्रयोः रडार यन्त्रस्थलेषु शस्त्रभण्डारेषु सैन्यलक्ष्येषु च सटीक प्रहारः कृतः। भारतेन भारतीय युद्धविमानैः वायु प्रक्षेपास्त्राणाम् उपयोगेन रफीकी, मुरीद, चकलाला, रहीमयार खान इत्यादिषु स्थलेषु लक्ष्यं कृतम्। अद्य नवदिल्ल्याम् ऑपरेशन सिन्दूर विषये वार्ताहर सम्मेलने विंग कमाण्डर व्योमिका सिंहः सशस्त्र सेनया कृतानां कार्याणां विवरणं प्रदत्तवती। सा सूचितवती यत् पाकिस्तान सैनिकाः अग्रिमक्षेत्राणि प्रति वर्धन्तः दृष्टाः। एतेषाम् अभिप्रायं स्पष्टं दृश्यते यत् पाकिस्तानं स्थितिम् इतोपि गभीरं कर्तुम् इच्छति। सा प्रतिपादयति यत् भारतीय सशस्त्र सेनाः परिचालन सज्जतायाः अवस्थायां सन्ति। सर्वेषां शत्रुकार्याणां प्रभाविरूपेण प्रतिकारः कृतः च। विंग कमाण्डर व्योमिका सिंहः अवदत् यत् पाकिस्तानस्य कार्याचरणस्य प्रतिक्रियारूपेण भारतीय सशस्त्र सेनया केवलं चिह्नितेषु सैन्यलक्ष्येषु एव सटीक प्रहारः कृतः। सा अवदत् यत् पसूर सियालकोट क्षेत्रयोः विमानस्थानकयोः च रडार स्थलानि अपि लक्षितानि। विंग कमाण्डर व्योमिका सिंहः सूचितवती यत् पाकिस्तान सेना ड्रोन यन्त्राणि दीर्घदूरपर्यन्तं प्रक्षेप्य अस्त्राणि योद्धृ विमानानि च उपयुज्य पश्चिमसीमायां निरन्तरम् आक्रमणं करोति। सा अवदत् भारतेन प्रभावीरूपेण आक्रमणानि निष्प्रभावी कृतानि। विंग कमाण्डर अवदत् यत् पाकिस्तान पक्षः श्रीनगरतः छलिया पर्यन्तं 26 स्थानेषु वायुमार्गेण प्रविष्टुं प्रयतते स्म। तैः उधमपुर, भुज, पठानकोट,
बठिंडा इत्यत्र वायुसेनास्थानकेषु देशस्य उपकरणानां कर्मचारिणां च क्षतिं कृतवन्तः। कर्नल कुरैशी इत्यनया उक्तं यत् पाकिस्तानेन गतरात्रौ पंजाबस्य वायुसेनास्थानकं लक्ष्यं कर्तुम् उच्चगति प्रक्षेपास्त्राणां प्रयोगं कृतः। तथा च ते श्रीनगर, अवंतीपुर, उधमपुर इत्येतेषु स्वास्थ्य सुविधासु, विद्यालयेषु च आक्रमणं कृतवन्तः। सा अवदत् भारतीय सशस्त्र सेना स्थितिम् अप्रवर्धनाय प्रतिबद्धा अस्ति, यद्यपि पाकिस्तानः प्रतीकारं न कुर्यात्। विंग कमांडर व्योमिका सिंहः अपि पाकिस्तानस्य दुर्भावनापूर्णं मिथ्यासूचना प्रसाराभियानमपि सूचितवती, यत् ते भारतीय S-400 प्रणालीं नष्टं कृतवन्तः। सूरतगढ़ सिरसा नगरयोः विमानक्षेत्रौ चापि नष्टं कृतवन्तः। पाकिस्तानेन प्रसारितानि एतानि मिथ्याभ्रामक साक्ष्याणि सा निर्विवादरूपेण अस्वीकृतवती। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एयर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। भारतेन मे मासस्य 7 दिने आरब्धस्य ऑपरेशन सिंदूर इत्यस्य अनन्तरं पाकिस्ताने जैश ए मोहम्मद अथ च लश्करे तैयब्बा इत्यनयोः आतंकी गुल्मयोः 5 कुख्याताः आतंकवादिनः व्यापादिताः। सूत्राणाम् अनुसारेण एतेषु आतंकवादिषु मुदस्सर खादियान खास उर्फ अबू जुंदालः, मौलाना मसूद अजहरस्य निकट संबंधी हाफिद मोहम्मद जमीलः, मोहम्मद यूसुफ अजहरः, खालिद उर्फ अबू अक्षा अथ च मोहम्मद हसन खानः सम्मिलिताः सन्ति। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः रूस यूक्रेन देशाभ्यां 30 दिवसेभ्यः युद्धविरामस्य आवश्यकतां प्रतिपादितवान्। तेन सञ्चेतितं यत् उल्लङ्घनं विहिते सति नूतन प्रतिबन्धाः स्थापयिष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी अद्य रक्षामन्त्रिणा राजनाथ सिंहेन अथ च सैन्यत्रयस्य प्रमुखैः सह उपवेशनम् अकरोत्। राष्ट्रिय सुरक्षा परामर्शदः अजीत डोभालः अपि उपवेशने उपस्थितः अवर्तत। पाकिस्तानं विरुध्य भारतस्य प्रत्युत्तरित कार्याचरणस्य मध्ये इदम् उपवेशनं राजधान्यां नवदिल्ल्यां प्रधानमन्त्री आवासे अभवत्। अद्य शंघाई नगरे शरसन्धान विश्व चषक स्पर्धायाः द्वितीयस्तरे भारतदेशेन 3 पदकानि विजितानि। अन्तिमस्पर्धायाम् अभिषेक वर्मा, ओजस देवताले, ऋषभ यादव इत्येतेषां संयुक्तदलेन मैक्सिको दलं पराजितम्। स्वर्णपदकं च प्राप्तम्। प्रशासनेन समाभ्यः प्रसारणवाहिनीभ्यः परामर्शः प्रसारितः यत् ताः सामुदायिक जागरूकताभियानम् अतिरिच्य निज कार्यक्रमेषु नागरिक सुरक्षा प्रतिबद्धिता। मुख्यवार्ताः पुनरेकवारम्। भारत पाकिस्तान देशौ युद्धविरामे साहमत्यं प्रकटितवन्तौ। ऑपरेशन सिंदूर इत्यस्य अंतर्गत पाकिस्ताने जैश ए मोहम्मद अथ च लश्करे तैयब्बा इत्यनयोः आतंकी गुल्मयोः 5 कुख्याताः आतंकवादिनः व्यापादिताः। अमेरिकायाः राष्ट्रपतिः डोनाल्ड ट्रम्पः रूस यूक्रेन देशाभ्यां 30 दिवसेभ्यः युद्धविरामस्य आवश्यकतां प्रतिपादितवान्। इति वार्ताः।